द्वादशस्कन्धः अथ तृतीयोऽध्यायः थर्ड चैप्टर रागं जोन्पुरी। श्रीशुक उवाच दृष्ट्वात्मनिजये व्यग्रान् नृपान् हसति भूरियम् अहो मा विजिगीषन्ति मृत्योः क्रीडनका नृपाः कामयेष नरेन्द्राणां मोघस्याद् विदुषामपि येन फेनोपमे पिण्डे ये ते विश्रम्बिता नृपाः पूर्वं निर्जित्य षड्वर्गं जेष्यामः राजमन्त्रिणः ततस्तचिवनौ तच ततः सचिव पौराप्त करीन्द्रानस्य कण्टकान् एवं क्रमेण जिष्यामः पृथ्वीं सागरमेखलाम् इत्याशाबद्ध हृदया न पश्यन्ति अन्तिकेन्तकम् समुद्रावरणां चित्वा मां विशन्ति अब्धिमोजसा कियदात्मजयैस्यैतन्न मुक्तिः आत्मजये फलम् या विसृज्यैव मनवः तत्सुताश्च कुरुद्वः गतायतागतं युद्धे तां मां जेष्यन्ति अबुद्धयः मत्कृते पितृपुत्राणां भ्रातॄणां चापि विग्रहः जायते हि असतां राज्ये ममताबद्धचेतसाम् ममैवेयं मही कृत्स्ना न ते मूढेति वादिनः स्पर्धमानामितो गृह्णन्ति म्रियन्ते ये मत्कृते नृपाः पितुः नौषो भरतोऽर्जुनः मान्धाता सगरो रामः खट्वाङ्गः दुन्दुहा रघुः ऋणबिन्दुर्ययातिश्च शर्यातिः शब्ददुर्गयः भगीरथः कुवलयाश्वः ककुस्तः नैषधो नृगः हिरण्यकशिपुर्वृत्तः रावणो लोकरावणः नमुचिः शम्बरो भौमः हिरण्याक्षो ततारकः अन्ये च पदमो दैत्या राजानो ये महेश्वराः सर्वे सर्वविदः शूराः सर्वे सर्वजितोजिताः ममता मय्यवर्तन्त कृत्वोच्चैर्मत्यधर्मिणः कथावशेषा काले नहि अकृताताः कृता विभो कदा इमास्ते कथिता महीयसाम् पिताय लोकेषु यशः परेयुषाम् विज्ञान वैराग्य विवक्षया विभो वचो विभूतिः न तु पारमार्थ्यम् यस्तोत्तम श्लोक गुणानुवादः सङ्गीयते भीक्ष्णममङ्गलग्नः तमेव नित्यं शृणुयादभीक्ष्णम् कृष्णे मला भक्तिमभीप्समानः राजोवाच केनोपायेन भगवन् कलेर्दोषान् कलौ जनाः विनमिष्यन्ति उपचितान् तन्मे ब्रूहि यथा मुन्ये युगानि युगधर्माश्च मानं प्रलयकल्पयोः कालयस्य ईश्वररूपस्य गतिं विष्णोः महात्मनः श्रीशुक उवाच कृते प्रवर्तते धर्मः चतुष्पादजनैर्दः सत्यं दया तपोदानम् इति पादः विभो नृप सन्तुष्टाः करुणा मैत्राः शान्ता दान्ताः तितिक्षवः आत्मा रामा समदृशः प्रायशः श्रमणा जनाः त्रेतायां धर्मपादानां तुर्यांशो हीयते शनैः अधर्मपादैः अनृत हिंसा सन्तोष विग्रहैः तदा क्रिया तपोनिष्ठा नातिहिंस्रा नलम्पटाः त्रैवर्गिकाः त्रयी वृद्धा वर्णा ब्रह्मोत्तरा नृप तपस्तप्तिदया दानेषु अर्धं हसति द्वापरे हिंसा तुष्ट्यनृतद्वेषैः धर्मस्य अधर्मलक्षणैः यशस्विनो महाशालाः स्वाध्यायाध्ययने रताः आढ्या कुटुम्बिनो हृष्टा वर्णाः क्षत्रद्विजोत्तराः कलौ तु धर्महेतूनां तुर्यांशो धर्महेतुभिः एदमानैः क्षीयमानो हि
अन्ते सोऽपि विनङ्क्ष्यति तस्मिन् लुब्धा दुराचारा निर्दयाः शुष्कवैरिणा दुर्भगा भूरितर्ह्याश्च शूद्रदाशोत्तरा प्रजाः सत्त्वं रजस्तम इति दृश्यन्ते पुरुषे गुणाः कालसञ्चोदितास्ते वै परिवर्तन्त आत्मनि प्रभवन्ति यदा सत्त्वे मनोबुद्धीन्द्रियाणि च तदा कृतयुगं विद्यान् याने तपसि यदृचिः यदा धर्मार्थकामेषु भक्तिः भवति देहिनां तदा त्रेतारजो वृत्तिः इति जानीहि बुद्धिमान् यदा लोभस्तु असन्तोषः मानोदम्भो तमत्सरः कर्मणां चापि काम्यानां द्वापरं तद्रजस्तमः यदा मायानृतं तन्द्रा निद्रा हिंसा विषादनं शोकः मोहो भयं दैन्यं सकलिः तामसस्मृतः यस्मात् क्षुद्रदुषो मर्त्याः क्षुद्रभाग्या महाशनाः कामिनः वित्तहीनाश्च स्वैरिण्याश्च स्त्रियो सती तस्योत्कृष्टा जनपदा वेदाः पाखण्डदूषिताः राजानश्च प्रजाभक्षाः शिष्ट शिष्णोदरपरा द्विजाः अव्रता वटवोषौ च भिक्षवश्च कुटुम्बिनः तपस्विनो ग्रामवासा यासिनः त्यर्थलोलुपाः ह्रस्वकाया महाहारा भूर्यमत्यागदह्रियः शश्वत्कटुकभाषिण्यः चौर्यमायोरुसाहसाः पनयिष्यन्ति वै शूद्राः किराटाकूटकारिणः अनापद्यपि वंस्यन्ते वार्तां साधु जुगुप्सितां पदिं यक्ष्यन्ति निर्द्रव्यं प्रत्या अपि अखिलोत्तमं प्रत्यं विपन्नं पदयः कौलं गाश्चापयस्पिनीः पितृभ्रातृसुकृत्यातीन हित्वा सौरतसौहृदाः नादृश्यालसंवादा दीना स्त्रीणा खलु नराः शूद्रापति गृहीष्यन्ते तपोवेशोपजीविनः धर्मं वक्ष्यन्ति अधर्मज्ञा अधिरुह्योत्तमासनं नित्यमुद्विग्नमनसः दुर्भिक्षकरकर्षिणा कर्षिताः निरन्ने भूतले राजन् अनावृष्टिभयातुराः वासः अन्नपानशयन व्यवाय स्नानभूषणैः हीना पिशाच सन्दर्शा भविष्यन्ति कलौ प्रजाः कलो काकिनकेऽप्यर्थे विगृह्य त्यक्तसौहृदाः त्यक्षन्ति च प्रियान् प्राणान् हनिष्यन्ति स्वकानपि न रक्षिष्यन्ति मनुजाः सविरो पितरो अपि पुत्रान् सर्वार्थकुशलान् क्षुद्राः शिष्णोदरम्बराः कलौ न राजज्जगतां परं गुरुं त्रिलोकनाथानतपादपङ्कजं प्रायेण मर्त्या भगवन्तमच्युतं यक्ष्यन्ति पाकण्ठविभन्नचेतसः यन्नामधेयं प्रियमान आतुरः पतञ्स्खलन्गा विवशो गृह्णन् पुमान् विमुक्तकर्मार्गल उत्तमां गतिं प्राप्नोति यक्ष्यन्ति न तं खलु जनाः पुंसां कलिकृतान् दोषान् द्रव्यदेशात्मसम्भवान् सर्वान् हरति चित्तस्थः भगवान् पुरुषोत्तमः श्रुतः संकीर्तितो ध्यातः पूजितश्चादृतोऽपि वा ऋणां धुनोति भगवान् हृतिस्थः जन्मायुता शुभम् यथा हि स्थितो वह्निः दुर्वर्णं हन्ति तादुजम् एवमात्मगतो विष्णुः योगिनाम् अशुभाशयम् विद्याधव प्राण निरोध मैत्री तीर्थाभिषेक व्रतदान जप्यैः नात्यन्त शुद्धिं लभतेऽन्तरात्मा यथा हृदिस्ते भगवती अनन्ते तस्मात् सर्वात्मना राजन् हृदिस्थं कुरु केशवम् म्रियमाणो हि अविहितः ततो यासि परां गतिम् म्रियमाणे हि विध्येयः भगवान् परमेश्वरः आत्मभावं नयन्त्यन्त सर्वात्मा सर्वसंश्रयः
कलेर्दोष निधे राजन् अस्ति ह्येको महान् गुणः कीर्तनादेव कृष्णस्य मुक्तसङ्गः परं व्रजेत् कलेर्दोष निधे राजन् अस्ति हि एको महान् गुणः कीर्तनादेव कृष्णस्य मुक्तसङ्गः परं व्रजेत् कृते ध्यायतो विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायां खलौ तद् हरिकीर्तनात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे तृतीयोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवन स्मरणं गोविंद गोविंद। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।